नवग्रह स्तोत्र. श्री गणेशाय नमः. जपाकुसुमसंकाशं कश्यपेयं महाद्युतिं तमोरे सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधितशङ्करतुषारावं शिरोधारणवसाम्भवं नमामि शशिनं सोमं शम्भो मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्. कलिकाश्यामं रूपेण प्रतिबुधं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्. देवानां च ऋषीणां च गुरुकाञ्चनसम्मीपं बुद्धिभूतं त्रिलोकीशं तं नमामि बृहस्पतिं. हिमकुन्दमृणालाभं दैत्यानापरं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्. नीलाञ्जनं समाभासं रविपुत्रयमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्. अर्धकाय महावीर्य चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहु प्रणमाम्यहम्. पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रात्मकं घोरं तं केतु प्रणमाम्यहम्. श्रीव्यासमुखोद्गीतं यः पठेत सुसमाहित दिवा वा यदि वा रात्रौ विविधशान्तिर्भविष्यति. नरनारीनृपाणा च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्. ग्रहनक्षत्राजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमयन्ति व्यासो ब्रूते न संशयः इति श्रीवेदव्यासविरचितम् आदित्यनवग्रहस्तोत्र सम्पूर्णम्.